शनि शनिश्चराय नमः शनिवारविशेष श्रवणकृतात् शनिस्तोत्र नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णे तवै नमः नमो दीर्घाय शुष्काय कालदंश्रनमस्तुते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमूक नमस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयलाय च अधो नमस्ते नमस्तेस्तु संवर्तक नमस्तु ते नमो मन्दगते तुव्यं निःशिषाय नमो स्तुते तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्णमस्ते कश्यपात्मजसो न वे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे देववाराोऽहमुपागत एवं स्तुतः सदा ग्रहराजो महाबलः